अथ श्रीगणेशाष्टोत्तरशतनामस्तोत्रम्। ॐ श्रीगणेशाय नमः। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः। अग्निकर्वचिदीन्द्रश्रीप्रदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः शर्वतनयः शर्वरीप्रियः। सर्वात्मकसृष्टिकर्ता देवो नीकाचितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः। द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः। लम्बोदरशूर्पकर्णो हरर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः। पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धसिद्धार्चितपदाम्बुजः। बीजपूरफलासक्तो वरदः शाश्वतः कृती विद्वत्प्रियो वीतभयो गदीचक्रीक्षु चापधृत्। श्रीदोज उत्पलकर श्रीपते स्तुतिहर्षितः कुलाद्रिबेता जटिलः कलिकल्मषनाशनः। चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः। शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः। प्रमथदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो निधेर्नागराजयज्ञोपवीतवान्। स्थूलकण्ठस्वयंकर्ता सामघोषप्रियः परः स्थूलतुण्डो ग्रणीर्धीरो वागीशः सिद्धिदायकः। दूर्वाबिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः। स्वलावण्यसुधासार जितमन्मथविग्रहः समस्तजगदाधारो मायी मूषकवाहनः। हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुम्। तुष्टाव शङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम्। दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते। इति विघ्नेश्वराष्टोत्तरशतनामस्तोत्रम्।